नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नागरी निर्दूदाखिलघोरपानिगरि प्रत्यक्षमाहेश्वरी प्रालेयाजलवंशपावनकरी काशीपुरादीश्वरी भिक्षां देहि कृपावलम्बनकरि मादान्नपूर्णेश्वरी नानारत्नविचित्रभूषणकरी हेमाम्बराडम्बरी उक्ताहारविलम्बमानविलस दक्षोजकुम्भान्धरी काश्मीरागरुवासिदाङ्गरुजिरा काशीपुरादीश्वरी। भिक्षां देहि कृपावलम्बन करी मादान्नपूर्णेश्वरी योगानन्दकरी रुभुक्षयकरी धर्मैकनिष्ठाकरी चन्द्रार्कानलभासमालनहरी त्रैलोक्यरक्षाकरी सर्वैश्वर्यकरी तपफलकरि കാശീപുരാതീശ്വരി ഭിക്ഷാം ദേഹി കൃപാവലംബനകരീ മാതാന്നപൂർണേശ്വരി കൈലാസാചലഗന്ധരാലയകരി ഗൗരി ഉമാശങ്കരീ കൗമാരി നിഗമാർത്ത ഗോചരകരി ഓങ്കാര ബീജാക്ഷരീ मोक्षद्वारकवाडपाडनगरी काशीपुरादीश्वरी भिक्षां देहि कृपावलम्बनगरी मादान्नपूर्णेश्वरी दृश्या ब्रह्माण्डभाण्डोदरी लीलानाडगसूत्रलेखनकरी विज्ञानदीपांगुरी विश्वेशमनप्रसादनकरी विश्वेशमनप्रसादन काशीपुरादीश्वरी भिक्षां देहि कृपावलम्बन मादान्नपूर्णेश्वरी दिक्षान्तसमस्तवर्णनिकरी शम्भुप्रिया शाङ्करी काश्मीरत्रिपुरेश्वरी त्रिनयनी विश्वेश्वरी शर्वरी स्वर्गद्वार गवाडपाडनकरी काशीपुराधीश्वरी देहि कृपावलम्बनकरी मादान्नपूर्णेश्वरी उर्वी सर्वजनेश्वरी जयगरी मादा कृपासागरी नारीनीलसमानकुन्दरी नित्यान्न दानेश्वरी साक्षान् मोक्षगरी सदाशुभगरी काशीपुरादीश्वरी भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी देवी सर्वविचित्ररत्नरुजिरा दाक्षायणी सुन्दरी मामासाधुभयोदरा प्रियकरी सौभाग्यमाहेश्वरी भक्ताभीष्टकरी सदाशुभकरी काशीपुरादीश्वरी भिक्षां देहि कृपावलम्बन करि माधानपूर्णेश्वरी चन्द्रार्कानलकोडि कोडिसदृशी चन्द्रां शुभिम्बादरी चन्द्रार्काग्निसमानकुण्डलधरि चन्द्रार्कवर्णेश्वरी माला पुस्तकपाशाङ्कुशधरि काशीपुरादीश्वरी भिक्षां देहि कृपावलम्बनकरी मादान्नपूर्णेश्वरी रत्राणकरी महाभयकरी मादाकृपासागरी सर्वानन्दकरी सदा शिवगरी विश्वेश्वरि श्रीधरि दक्षाक्रन्दकरि निरामय काशीपुरादीश्वरी भिक्षां देहि कृपावलम्बनहरी मातान्नपूर्णेश्वरी अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती माता च पार्वती देवी पिता देवो महेश्वर बान्धवा शिवभक्ताश्च स्वदेशो भुवनत्रयम्